लिनक्स एन्वायरन्मेन्ट् अपि च तस्य कुशलतापूर्वक उपयोगस्य विषये विद्यमानेऽस्मिन् पाठे भवद्भ्यः स्वागतम्। अस्मिन् पाठे दर्शितान् सचित्रदृष्टान्तान् परीक्षयितुं तादृशं सङ्गणकमपेक्षितं यत्र लिनक्स भवेत् अपि च आपरेटिंग सिस्टम् रूपेण उबुन्तु भवेत्। भवन्तः लिनक्स आपरेटिंग सिस्टम् जानन्ति अपि च भवद्भ्यः कमाण्ड, फाइल सिस्टम्, शेल इत्यादीनां मूलभूतज्ञानम् अस्ति इति अहं भावयामि। यदि भवन्तः आसक्ताः अथवा विषयेऽस्मिन् इतोप्यधिकं ज्ञातुमिच्छन्ति तर्हि अस्मिन् जालपुटे विद्यमानं पाठं पश्यन्तु। अहमत्र एतत् ट्युटोरियल् निमित्तं उबुन्तु 10.10 इत्यस्य प्रयोगं कुर्वन् अस्मि। अपि च लिनक्स इति अक्षरसंवेद्यमस्ति। अत्र ये आदेशाः उपयुज्यन्ते ते लघ्वक्षरैः भवन्ति। यदि नास्ति तर्हि सूचितं भवति। लिनक्स एन्वायरन्मेन्ट् इत्येतत् आपरेटिंग सिस्टम् भवता सह कथं व्यवहरति, तत् भवतः आदेशानां कृते कथं प्रतिक्रियां ददाति, अपि च भवतः कार्याणि कथं इंटरप्रेट् करोति इत्यादिकं निर्धारयति। शेल इत्यस्य व्यवस्थापरिवर्तनेन लिनक्स इत्येतम् इतोप्यधिकं व्यवस्थापयितुं शक्नुमः। सामान्यतः शेल इत्यस्य स्वभावः शेल वेरिएबल द्वारा निर्धारितं भवति। प्रमुखतया द्वे शेल वेरिएबल्स् स्तः, एन्वायरन्मेन्ट् वेरिएबल्स्, लोकल वेरिएबल्स् च। एन्वायरन्मेन्ट् वेरिएबल इत्येतत् उपयोक्तुः सम्पूर्णक्षेत्रे उपलब्धं भवति। एतानि शेल द्वारा रचितेषु सब शेल मध्ये अपि उपलब्धं भवति। शेल मध्ये यथा स्क्रिप्ट् अस्ति तथा। लोकल वेरिएबल इत्येतत् निर्बन्धितरूपेण सीमितप्रदेशे उपलब्धं भवति। एतानि शेल द्वारा निर्मितेषु सब शेल मध्ये उपलब्धं न भवति। वयम् अस्मिन् पाठे मुख्यतया एन्वायरन्मेन्ट् वेरिएबल विषये चर्चयन्तः स्मः इत्यतः प्राथम्येन वयं शेल वेरिएबल इत्येतेषां वेल्यू कथं द्रष्टव्यमिति जानीयाम। प्रस्तुते शेल मध्ये सर्वाणि वेरिएबल्स् द्रष्टुं वयं कमाण्ड सेट् चालयामः। टर्मिनल मध्ये एवं टङ्कयन्तु सेट् स्पेस् वर्टिकल बार मोरे अपि च enter नुदन्तु। वयं सर्वाणि प्रस्तुतानि शेल वेरिएबल्स् द्रष्टुं शक्नुमः। उदाहरणार्थं होमे एन्वायरन्मेन्ट् वेरिएबल पश्यन्तु, अपि च तस्मै नियुक्तं वेल्यू अपि पश्यन्तु। सूचीं प्रति गन्तुं enter नुदन्तु। ततः बहिरागन्तुं Q इति नुदन्तु। अत्र वेरिएबल इत्यस्य सूचिः सुनियोजितरूपेण मल्टिपेज आउटपुट रूपेण च द्रष्टुं सेट् मध्ये स्थितं आउटपुट इत्येतं मोरे कृते रिडायरेक्ट् कृतं वर्तते। केवलं एन्वायरन्मेन्ट् वेरिएबल द्रष्टुं env इत्यादेशं चालयन्तु। टर्मिनल मध्ये एवं टङ्कयन्तु env स्पेस् वर्टिकल बार मोरे अपि च enter नुदन्तु। उदाहरणार्थं /bin/bash इति वेल्यू युतं शेल वेरिएबल पश्यन्तु। पुनः सूचीतः बहिरागन्तुं Q इति नुदन्तु। अधुना वयं लिनक्स मध्ये विद्यमानानि कतिचन मुख्यानि एन्वायरन्मेन्ट् वेरिएबल विषये चर्चां कुर्मः। वयमत्र अस्मदीयप्रदर्शनार्थं बाश शेल उपयुञ्ज्महे। विविधानि शेल्स् विभिन्नशैलीषु कस्टमाइज़ भवति। वास्तविकतया वेरिएबल इत्येतानि किं सङ्गृह्णन्ति इति द्रष्टुं वयं एचो आदेशेन सह निर्दिष्टस्य वेरिएबल नाम्नः पृष्ठतः $चिह्नम् उपयोक्तव्यम्। वयं प्रथमतया शेल इति एन्वायरन्मेन्ट् वेरिएबल पश्यामः। एतत् प्रस्तुतस्य शेल इत्यस्य नाम सङ्गृह्णाति। शेल वेरिएबल इत्यस्य वेल्यू द्रष्टुं टर्मिनल मध्ये एचो स्पेस् $शेल इति च बृहदक्षरैः टङ्कयित्वा enter नुदन्तु। अत्र /bin/bash इत्येतत् शेल अस्ति यत्र वयं कार्यं कुर्वन्तः स्मः। अग्रिमं वेरिएबल होमे अस्ति। यदा वयं लिनक्स मध्ये लॉगिन् भवामः तदा तत् अस्मान् सामान्यतया अस्मदुपयोक्तृनामयुक्तसन्धारिकां प्रति नयति। एतस्याः सन्धारिकायाः होमे डायरेक्ट्री इति नाम, अपि च एषा एव होमे वेरिएबल मध्ये प्राप्यते। वेल्यू द्रष्टुं टर्मिनल मध्ये एचो स्पेस् $, अपि च होमे इति बृहदक्षरैः टङ्कयित्वा enter नुदन्तु। path इति अग्रिमम् एन्वायरन्मेन्ट् वेरिएबल अस्ति। path वेरिएबल इत्यत्र सन्धारिकायाः निखरपथम् अस्ति, अपि च एतस्मात् शेल इति एक्जिक्यूटेबल आदेशान् अन्विषति। अधुना path वेरिएबल इत्यस्य वेल्यू पश्यामः। पुनः टर्मिनल मध्ये एचो स्पेस् $, इति अपि च बृहदक्षरैः path इति टङ्कयित्वा enter नुदन्तु। मम सङ्गणके तत् दृश्यते। /user/local/sbin/user/local/bin
/user/sbin/user/bin इत्यादि। एतद् एकस्मात् सङ्गणकात् अपरसङ्गणकं प्रति भिन्नं भवति। एषा काचित् सन्धारिकानां सूची अस्ति, अपि च एषा कोलोन द्वारा विभक्तमस्ति। अतः शेल इति अस्यां सूच्यां विद्यमानान् एक्जिक्यूटेबल आदेशान् अन्विषति। वयमपि अस्मदीयसन्धारिकाम् अस्यां सूच्यां योजयितुं शक्नुमः। एतेन अस्माकं सन्धारिका अपि शेल द्वारा अन्विष्यते। एवम् अस्मदीयसन्धारिकां सूच्यां मेलयितुं टर्मिनल मध्ये पथ इति बृहदक्षरैः विलिख्य $, अपि च बृहदक्षरैः path:/home/ अपि च अस्माकं सन्धारिकायाः नाम टङ्कयन्तु। अधुना वयं यदि पथ इत्यस्य वेल्यू एकं कुर्मः चेत् अस्माकं सन्धारिका अपि पथ वेरिएबल इत्यस्य अङ्गमस्ति। पश्यन्तु, सन्धारिका अत्र अस्ति। अपरं विशिष्टं वेरिएबल इत्युक्ते लोगनेम। एतत् क्रियाशीलोपयोक्तॄणां नामानि सङ्गृह्णाति। एतद् वेल्यू द्रष्टुं एचो स्पेस् $logname इति टङ्कयित्वा enter नुदन्तु। वयं यदा टर्मिनल उद्घाटयामः तदा एकं $चिह्नं पश्यामः। तदेव प्रॉम्प्ट् अस्ति। तत्रैव वयम् आदेशान् लिखामः। एतत् प्रधानं प्रॉम्प्ट् स्ट्रिंग अस्ति, यच्च ps1 इति एन्विरोन्मेंट वेरिएबल इत्येतत् प्रतिनिधीकरोति। अत्र अप्रधानं प्रॉम्प्ट् स्ट्रिंग अपि अस्ति। अस्माकम् आदेशः यदि बृहन् अस्ति, अपि च तस्य दैर्घ्यं पङ्क्तिमेकाम् अतिरिच्य अस्ति, तर्हि सः द्वितीयपङ्क्तौ ग्रेटर थान् चिह्नेन आरभ्यते। एतत् सेकेण्डरी प्रॉम्प्ट् चिह्नमस्ति, यच्च ps2 इति एन्विरोन्मेंट वेरिएबल इत्येतत् प्रतिनिधीकरोति। सेकेण्डरी कमाण्ड प्रॉम्प्ट् इत्यस्य मौल्यं द्रष्टुं टर्मिनल मध्ये एचो स्पेस् $ps2 इति टङ्कयित्वा enter नुदन्तु। वयं प्राथमिकं प्रॉम्प्ट् चिह्नं परिवर्तयितुं शक्नुमः। अधुना इत्येतत् प्रॉम्प्ट् रूपेण यदि स्थापयितुमिच्छामः तर्हि ps1 अपि च कोट् इत्यन्तरे इति टङ्कयित्वा enter नुदन्तु। अधुना चिह्नं परिवर्त्य चिह्नं प्रॉम्प्ट् रूपेण दृश्यते। वयम् इतोपि विशिष्टं कर्तुं शक्नुमः। अर्थात् वयम् अस्माकम् उपयोक्तृनाम प्रॉम्प्ट् रूपेण दर्शयितुं शक्नुमः। ps1 कोट् इत्यन्तरे $logname इति बृहदक्षरैः टङ्कयित्वा enter नुदन्तु। अधुना मम उपयोक्तृनाम एव प्रॉम्प्ट् रूपेण दृश्यते। पूर्ववत् कर्तुं ps1 कोट् इत्यन्तरे $इति टङ्कयित्वा enter नुदन्तु। वयं बहूनि एन्विरोन्मेंट वेरिएबल कृते मौल्यं निर्धारितवन्तः। परं स्मर्यताम्, एतानि परिवर्तनानि केवलं प्रस्तुतकालांशस्य कृते एव सीमितं वर्तते। उदाहरणार्थं वयमधुना एव पथ इतीदं वेरिएबल अस्माकं सन्धारिकायां योजितवन्तः। यदि वयम् एतत् टर्मिनल पिधाय पुनः नूतनं टर्मिनल उद्घाट्य पथ वेरिएबल इको कृत्वा परिशीलयामः तर्हि वयं चकिताः भवामः, यतोहि पूर्वतनपरिवर्तनानि अधुना न दृश्यन्ते। एतानि परिवर्तनानि शाश्वतरूपेण कथं करणीयमिति अग्रिमेषु पाठेषु वयं ज्ञास्यामः। वयम् इतः प्राक् एक्सिक्यूट् कृतम् आदेशं यदि पुनः एक्सिक्यूट् कर्तुमिच्छामः तर्हि कथं कुर्मः? किम् अस्माभिः सह पुनः टङ्कनीयः? नैव। एतन्निमित्तं बहवः परिहाराः सन्ति। प्रथमतया, यदि भवन्तः अप एरो कीलं नुदन्ति तर्हि अस्माभिः टङ्कितः अन्तिमादेशः दृश्यते। यदि वयं तत् कीलं नुत्वा गृह्णीमः तर्हि तत् पूर्वं टङ्कितान् सर्वान् अपि आदेशान् दर्शयति। प्राक् गन्तुं डाउन कीलं नुदन्तु। परं यदा भवन्तः सर्वान् आदेशान् एकत्र एव पश्यन्ति तदा सर्वे सम्मर्दयुताः दृश्यन्ते। अतः हिस्टोरी इति आदेशस्य उपयोगः अनुकूलकरः। प्रॉम्प्ट् मध्ये हिस्टोरी इति टङ्कयन्तु, अपि च enter नुदन्तु।
पश्यन्तु प्रयुक्ताः सर्वे अपि आदेशाः अत्र दृश्यन्ते। यदि भवन्तः दीर्घसूच्यपेक्षया केवलम् अन्तिमां 10 आदेशान् द्रष्टुम् इच्छन्ति तर्हि हिस्टोरी स्पेस् 10 इति टङ्कयित्वा enter नुदन्तु। अत्रावधीयताम् यत् अस्यां सूच्यां प्रत्येकमपि आदेशः क्रमसङ्ख्यानुयुतः अस्ति। यदि किञ्चन निर्दिष्टम् आदेशं पुनरावर्तयितुमिच्छन्ति तर्हि आश्चर्यसूचकचिह्नेन समम् आदेशस्य क्रमसङ्ख्यां टङ्कयन्तु। अत्र सा 442। एतेन एचो स्पेस् $path इति एक्सिक्यूट् भवति। भवन्तः यदि अन्तिमादेशं पुनः एक्सिक्यूट् कर्तुमिच्छन्ति तर्हि आश्चर्यसूचकचिह्नं वारद्वयं टङ्कयित्वा enter नुदन्तु। अधुना वयं टिल्डा इति पर्यायं पश्यामः। टिल्डा इति अक्षरं गृहसन्धारिकां गन्तुं विद्यमानः लघुमार्गः अस्ति। चिन्तयन्तु यत् भवतां गृहसन्धारिकायां टेस्टट्री इति नाम्ना किञ्चन सन्धारिका अस्ति। यदि तत्र गन्तव्यं तर्हि सीडी स्पेस् /testtree इति टङ्कयन्तु। अलम्। एवं वयं प्रस्तुतप्राक्तनसन्धारिकयोः मध्ये सञ्चरणाय एषः आदेशः साहाय्यं करोति। सीडी - अथवा केवलं सीडी - उदाहरणार्थं वयमधुना टेस्टट्री इति सन्धारिकायां स्मः। इतः प्राक् वयं होमे सन्धारिकायाम् आस्म। तर्हि अधुना वयं सीडी स्पेस् - इति यदि टङ्कयित्वा enter नुदामः तर्हि होमे सन्धारिकां गच्छामः। पुनः यदि इमम् आदेशं चालयन्ति तर्हि भवन्तः पुनः टेस्टट्री सन्धारिकां प्रत्यागच्छन्ति। एलियस् इति अन्तिमः महत्त्वपूर्णः च आदेशः अस्ति। कदाचित् भवतां समीपे दीर्घादेशाः भवन्ति ये च वारं वारं चालनीयाः भवन्ति। एतादृशसन्दर्भेषु वयं तस्मै आदेशाय किञ्चन लघुनाम दत्त्वा दीर्घादेशस्य स्थाने एतत् लघुनाम उपयोक्तुं शक्यते। अस्माभिः उपयुज्यमानायाः म्यूजिक इति सन्धारिकायाः श्रेणी दीर्घा अस्ति इति चिन्तयामः। तर्हि भवन्तः अस्यै किञ्चन लघुनाम दातुं शक्नुवन्ति। एलियस् स्पेस् सीडी म्यूजिक इक्वल टु डबल कोट् मध्ये सीडी स्पेस् /home/arc/files/entertainment/music इति टङ्कयित्वा enter नुदन्तु। अधुना भवन्तः यदि इमां सन्धारिकां गन्तुमिच्छन्ति तर्हि केवलं सीडी म्यूजिक इति टङ्कयित्वा enter नुदन्ति चेत् अलम्। पश्यन्तु वयमधुना म्यूजिक सन्धारिकायां स्मः। वयमधुना इतः प्राक्तनां सन्धारिकां गन्तुं प्रॉम्प्ट् मध्ये सीडी स्पेस् - इति टङ्कयितुं शक्नुमः। लघुनाम निष्कासयितुं उनालियास् स्पेस् सीडी म्यूजिक इति टङ्कयित्वा enter नुदन्तु। अधुना पुनः सीडी म्यूजिक इति आदेशं चालयन्तु। कमाण्ड वास् नोट् फाउण्ड इति दोषं पश्यन्ति। चिन्तयन्तु यत् अस्माकं वर्किंग सन्धारिकायां टेस्ट1 इति अपि च टेस्ट2 इति सन्धारिकाद्वयम् अस्ति इति। अपि च वयं यदि आरएम टेस्ट1 इति आदेशं चालयामः तर्हि टेस्ट1 इति नष्टं भवति। यथा वयं जानीमः यत् आरएम आदेशस्य -i इति विकल्पः परस्परनाशनप्रक्रियां करोति इति। अतः वयं एलियस् इतीदं एलियस् आरएम इक्वल टु कोट् इत्यस्यान्तरे आरएम स्पेस् -i इति व्यवस्थापयितुं शक्नुमः। अधुना वयं यदा आरएम इत्यादेशं चालयामः तदा यथार्थतया आरएम -i इति चालनीयम्। अतः यदा टेस्ट1 इति नष्टं भवति तदा सिस्टम् इति टेस्ट2 इत्यस्य नाशनात् प्राक् पृच्छति। एवं च भवन्तः अस्मिन् पाठे एन्वायरन्मेन्ट् वेरिएबल विषये, हिस्टोरी तथा च एलियस् इत्येतेषां च विषये ज्ञातवन्तः स्मः। अत्र असौ पाठः समाप्यते। स्पोकन ट्युटोरियल प्रोजेक्ट टाक् टु अ टीचर इति परियोजनायाः भागः अस्ति। इमं प्रकल्पं राष्ट्रिय साक्षरता मिशन इति संस्था ICT MHRD भारतसर्वकारः इत्यस्य माध्यमेन समर्थितवती अस्ति। अधिकविवरणार्थं spoken-tutorial.org/nmeict-intro इत्यत्र पश्यन्तु। अस्य पाठस्य अनुवादकः प्रवाचकश्च वासुदेवः। धन्यवादः।